दशमस्कन्धः अथ चतुस्त्रिंशोऽध्यायः 34th chapter from sloka 18 इत्यनुज्ञाप्यदाशार्हम् परिक्रम्याभिवन्द्य च दर्शनो दिवं यातः कृष्णात्नन्दश्च मोचितः परिक्रम्याभिवन्द्य च सुदर्शनो दिवं यातः कृष्णात्नन्दश्च मोचितः निशाम्य कृष्णस्य तदात्मवैभवम् व्रजौकसो विस्मितचेतसस्ततः समाप्य तस्मिन् नियमं पुनर्व्रजम् नृपाययुस्तत्कथयन्त आदृताः कदाचित् अथ गोविन्दः रामश्च अद्भुत विक्रमः निजह्रतुर्वने रात्र्याम् मध्यगौ व्रजयोषिता वदीयमानौ ललितम् श्रीजनैर्बद्धसौहृदैः स्वलङ्कृतानुलिप्ताङ्गौ रग्विनौ विरजोऽम्बरौ निशामुखं मानयन्तौ मुदितोडुपतारकम् मल्लिका गन्धमत्ताली पुष्टं कुमुदवायुना जगतुः सर्वभूतानां मनश्रवणमङ्गलम् तौ कल्पयन्तौ युगपत् स्वरमण्डलमूर्छितम्
जगतः सर्वभूतानां मनश्रवणमङ्गलम् तौ कल्पयन्तौ युगपत् सरमण्डलमोक्षितम् गोप्यः तद्गीतमाकर्ण्य गोप्यः तद्गीतमाकर्ण्य मूर्छिता नाविदन् नृप मूर्छिता नाविदन् नृप संसद्दुकूलमात्मानम् त्रस्तकेशस्रजं ततः गोप्यः तद्गीतमाकर्ण्य मूर्छिता नाविदन् नृप संसद्दुकूलमात्मानं स्रस्तकेशस्रजं ततः एवं विक्रीडतो स्वैरम् गायतो सम्प्रमत्तवत् शङ्खचूड इति ख्यातः धनदानुचरोऽभ्यगात् एवं विक्रीडतो स्वैरम् गायतो सम्प्रमत्तवत् शङ्खचूड इति ख्यातः धनदानुचरोऽभ्यगात् तयोर्निरीक्षतो राजन् तन्नाथं प्रमदाजनम् रोषन्तं कालयामास दिशि उदीच्यामशङ्कितः तयोर्निरीक्षतो राजन् तन्नाथं प्रमदाजनम् रोषन्तं कालयामास दिशि उदीच्यामशङ्कितः योषन्तं कृष्णरामेति विलोक्य स्वपरिग्रहम् यथागादस्युनाग्रस्ता प्रातरौ अन्वधावताम् रोषन्तं कृष्णरामेति विलोक्य स्वपरिग्रहम् यथागादस्युनाग्रस्ता भ्रातरो अन्वधावताम् मा वैष्टेति अभयारावौ शालहस्तौ तरस्विनो आसेदतुस्तं तरसा त्वरितं गुह्यकाधमम् सवीक्ष्य तावनुः प्राप्तौ कालमृत्यु इवोद्विजन् विसृज्य स्त्रीजनं मूढः राद्रवज्जीवितेच्छया प्राद्रवज्जीवितेच्छया
समीक्ष्यतावनुप्राप्तौ कालमृत्यो युवोद्विजन् विसृज्य स्त्रीजनं मूढः भ्रातृवज्जीवितेच्छया सम्मन्वधावद् गोविन्दः गोविन्दः तन्मन्वधावद् गोविन्दः यत्र यत्र स धावति यत्र स धावति यत्र यत्र स धावति जिगीषुः तच्छिरोरत्नम् जिगीषुः तच्छिरोरत्नम् जिगीषुः तच्छिरोरत्नम् तस्थौ रक्षन् स्त्रियो बलः तस्थौ रक्षन् स्त्रियो बलः तस्थौ रक्षन् स्त्रियो बलः तम् अन्वधावद् गोविन्दः यत्र यत्र स धावति जिगीषुः तच्छिरोरत्नम् तस्थौ रक्षन् स्त्रियो बलः अविदूर इवाभ्येत्य विदूरैवाभ्येत्य अविदूरैवाभ्येत्य शिरस्तस्य दुरात्मनः शिरस्तस्य दुरात्मनः शिरस्तस्य दुरात्मनः जहार मुष्टिनैवाङ्ग जहारमुष्टिनैवाङ्ग जहारमुष्टिनैवाङ्ग सह चूडामणिं विभुः चूडामणिं विभुः स चूडामणिं विभुः अविदूरैवाभ्येत्य शिरस्तस्य दुरात्मनः जहारमुष्टिनैवाङ्ग स चूडामणिं विभुः शङ्खचूडं निहत्यैवम् शङ्खचूडं निहत्यैवम् शङ्खचूडं निहत्यैवम् मणिम् आदाय भास्वरम् मणिम् आदाय भास्वरम् मणिम् आदाय भास्वरम् अग्रजाय ददात् प्रीत्या अग्रजाय ददात् प्रीत्या अग्रजाय ददात् प्रीत्या पश्यन्तीनां च योषिताम् पश्यन्तीनां च योषिताम् पश्यन्तीनां च योषिताम् शङ्खचूडं निहत्यैवम् मणिम् आदाय भास्वरम् अग्रजाय ददात् प्रीत्या पश्यन्तीनां च योषिताम् इति श्रीमद्भागवते महापुराणे श्रीमद्भागवते महापुराणे इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पारमहंस्यां संहितायां दशमस्कन्धे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे शङ्खचूडवधो नाम चतुस्त्रिंशोऽध्यायः पूर्वार्धे शङ्खचूडवधो नाम चतुस्त्रिंशोऽध्यायः